यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। अयि श्रेष्ठाः दर्शननिपुणाः गुणवन्तश्च प्रियाः दर्शकाः वार्तावल्याः नवेस्मिन् अंके इयमहं दीप्तिः सहृदयं वन्दे सर्वान्। संस्कृतानुरागिणः संस्कृतसमाराधकाः विवेकचक्षुष्मन्तश्च भूप्रियप्रेक्षकाः सर्वान् नौमि अयमहं नीतीशोऽपि अभिनवेस्मिन् अंके। नीतीश सत्यमिदं यदस्माकं श्रेष्ठाः एव भवन्ति अनुकरणीयाः यतो हि ते अस्मत्समक्षं सोत्कृष्टकृत्यानां प्रस्तुवन्ति उदाहरणं येन हि निश्चयेन भवति लोकः लाभान्वितः। आम्, तेषां कृत्यानि भवन्ति कर्तव्यबोधदृष्ट्या प्रेरितानि। तेषां च ज्ञानं नूनं भवति कर्ममार्गप्रभावितं, न केवलं मौखिकमेव तत्। यत्राधिकाराः तत्र तु अवश्यं हि कर्तव्याः। निश्चयेन स्वकर्तव्यानां सम्यक् उद्बोधनमेव प्रेरयति सुकृत्य सम्पादनाय मानवहिताय च। असम्यगुपयुक्तं हि ज्ञानं सुकुशलैरपि उपलभ्यं च विदितं चाननुष्ठितम्। वह ज्ञान ठीक नहीं जिसके होने पर भी कर्तव्य का बोध ना हो, और वह कर्तव्य भी ठीक नहीं जिसकी कोई सार्थकता ही ना हो। That which does not create awareness about one's duties is not true knowledge. That which does not have any relevance is not true duty. उत्प्रेरकं सुभाषितं। वस्तुतः सुशिक्षिताः एव कर्तव्यपरायणाः भवन्ति, न तु केवलं साक्षरजनाः। यतः साक्षरता संयुतस्य ज्ञानस्य सार्थकता तावद् न भवति पूर्णा यावत् सम्यक् कर्तव्यबोधः न भवेत्। सम्यक् अग्रे सरन्तः एतदेव कर्तव्यं वयं निभालयामः वैश्विक घटनाक्रमसंयुताभिः प्रवाही वार्ताभिः आभिः। क्वाड इत्याख्य विशिष्ट स्तर संबद्धं तत्क्षेत्र संपृक्तं च नेतृ समन्वितं प्रथमम् अन्तर्जालीय समुपवेशनं सम्बोधयता प्रधानमन्त्रिणा जगतः कल्याणाय एतत् क्षेत्रीयाः देशाः सर्वथा समर्थाः सित्स्यन्ते इत्याशा प्रकटिता। इह शिखर सम्मेलने प्रधानमन्त्रिणं मोदिनं समेत्य संयुक्त राज्य अमेरिकीयो राष्ट्रपतेः ऑस्ट्रेलिया जापान देशीयो प्रधानमन्त्रिणो च सम्मिलिताः आसन्। प्रधानमन्त्री नरेन्द्र मोदी स्वतन्त्रतायाः 75 वर्षपूर्त्यवसरे आयोज्यमाने स्वतन्त्रता स्मारके अमृत महोत्सवे विविध कार्यक्रमाणां विहितवान् शुभम् आरम्भम्। प्रधानमन्त्रिणा साबरमत्याश्रमात् पदयात्राम् एकां सम्प्रेष्य एतत् महोत्सव सम्बद्धानाम् अनेकेषां कार्यक्रमाणामपि विहितः समारम्भः। स्वामी चिद्भवानन्दस्य भगवद्गीतायाः किण्डल् इति तन्त्रपरं संस्करणं प्रधानमन्त्रिणा मोदिना दृश्यश्रव्यपरान्तर्जालमाध्यमेन विमोचितम्। अवसरेऽस्मिन् तेन भणितं यत् आत्मनिर्भर भारतद्वारा न केवलं भारताय अपि तु सम्पूर्णमानवतायै धनस्य मूल्यानां च निर्माणं भवेत् सुकरम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना दृश्यश्रव्यतन्त्रीय समुपवेशनमाध्यमेन भारत बांग्लादेशयोर्मध्ये फेनी नद्यां विनिर्मितस्य मैत्री सेतुः कृतम् उद्घाटनम्। एतेन सहैव प्रधानमन्त्रिणा त्रिपुरायाः सबरूम् इत्यस्मिन् स्थले एकीकृतान्वेषणारक्षिकेन्द्रस्थापनायै अपि शिलान्यासः विहितः, येन पूर्वोत्तरभारतस्य दक्षिणपूर्वेशियायाश्च मध्ये वाणिज्यसम्बन्धस्थापने प्रवृद्धिराप्स्यते। राष्ट्रपतिः रामनाथ कोविन्दः तमिलनाडो अन्ना विश्वविद्यालयस्य दीक्षान्तसमारोहे मुख्यातिथित्वेन अभूत् सम्मिलितः। राष्ट्रपतिना मेधाविछात्रेभ्यः अर्जिताः उपाधयः स्वर्णपदकानि च प्रदत्तानि। तेनोक्तं यत् नवशिक्षा नीत्या समाजे नैतिकता भारतीया संस्कृतिश्च मूलतः संवर्धयिष्येते। तीरथ सिंह रावतः उत्तराखण्डस्य जातः नवनिर्वाचितः मुख्यमन्त्री राज्यपालेन बेबी रानी मौर्येण मुख्यमन्त्रिपदस्य गोपनीयतायै शपथः ग्राहितस्तस्मै। पौड़ीगढ़वाल लोकसभासनात् सांसदेन तीरथेन उक्तं यत् असौ सर्वेषां सहयोगः समेषां विकासः इति मन्त्रमाश्रित्यैव सम्पादयिष्यति स्वकर्तव्यजातम्। भारतीय नौसेनायां स्कॉर्पियन इत्येतस्याः उच्चश्रेण्याः INS करंज इत्याख्यः तृतीय योद्धजलपोतः समभूत् सम्मिलितः। फ्रांस देशपरया प्ररचनया अन्वितोऽयं योद्धजलपोतः स्वदेशप्रविधिनैव विद्यते विनिर्मितः। एवम् आत्मनिर्भर भारतस्य मेक इन इंडिया अर्थात् अधिभारतं निर्माणस्य च अद्भुतम् उदाहरणमस्त्ययम्।
महाशिवरात्रि पर्वणः अवसरे सम्पूर्णेऽपि देशे प्रसिद्ध शिवमन्दिरेषु विशेष पूजार्चना आयोजिता। अस्मिन् वर्षे हरिद्वारे कुम्भमालक्ष्य विशिष्टं प्रथमं प्रमुखस्नानमपि साधुसज्जनैः श्रद्धालुभिश्च विहितम्। एतदवसरे केदारनाथे हिमनिर्मितस्य शिवलिङ्गस्यापि पूजा समनुष्ठिता। संयुक्त राज्य अमेरिकीयेन राष्ट्रपतिना जो बाइडेन इत्यनेन अनुशंसितं प्रायः $2 ट्रिलियन परिमित राशिपरं विधेयकम् अनुमतं तत्रत्य अमेरिकीय कांग्रेस आख्यया सभया। अनेन आर्थिक साहाय्यपरेण विधेयकेन संयुक्त राज्य अमेरिकायाः नागरिकाः कोरोना महामारीं नियन्तुं साहाय्यम् आप्स्यन्ति। दीप्ते, अत्र द्रष्टुं शक्यते यदस्माकं गौरवशालिनी सनातनी च संस्कृतिः निरन्तरं प्रवर्ध्यमाना वर्तते, नः प्रधानमन्त्रिणापि। सत्यम्, एकः एव सूर्यः सम्पूर्णां पृथ्वीं सम्पूरयति स्वप्रकाशेन। तथैव न केवलं भारतस्य कृते अपितु सम्पूर्णसंसाराय सूर्यदीप्तिः इव सन्मार्गप्रदर्शकस्वरूपा श्रीमद्भगवद्गीता राजते। असौ एव गीता सम्प्रति वर्तते 26 भाष्यसंहितारूपे समुपलब्धा। अयि सनातन संस्कृति संरक्षकाः प्रियप्रेक्षकाः, भारतीय मनस्विभिः शास्त्र निष्णात विद्वद्भिः विहितं परमं सुकृत्यमिदं प्रशंसद्भिः अस्माभिः प्रस्तूयते तद्यशःख्यापकं वृत्तमिदम्। भारतीय संस्कृतेः अप्रतिमो दार्शनिक ग्रन्थः श्रीमद्भगवद्गीता सम्पूर्णमपि विश्वम् आदर्श जीवन पद्धतौ नियोजयितुं नूनम् अत्यन्तोपकारी ग्रन्थत्वेन राजते। भारतीयैः महनीयैः मनीषिभिः एनमेव ग्रन्थविशेषम् आश्रित्य यथा समयं विरचितानि अनेकानि भाष्याणि स्वीयाद्वितीय मेधाशक्तिं समुपयुज्य। तावत् सद्यः एव भारती समुपासकेन प्रधानमन्त्रिणा स्वीये आवासे श्रीमद्भगवद्गीतायाः ऐतिहासिकानि भाष्याणि एकेन बृहद्ग्रन्थरूपेण लोकार्पितानि। अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणी। वस्तुतः देशस्य अमूल्यरिक्थरूपायाः श्रीमद्भगवद्गीतायाः महत्त्वपूर्णानि 20 भाष्याणि बृहद्ग्रन्थाकाररूपेण समुपन्यस्य विश्वाय उपायनं प्रदातुं सफलप्रयासपुरस्सरं गच्छति श्रेयो हि जम्मूस्थिताय धर्मार्थन्यासाय अथ च न्यासाध्यक्षाय दार्शनिकाय विदुषे डॉक्टर कर्ण सिंहाय। शंकराचार्य जी ने कह रखा है, भगवत गीता किंचित धीता गंगा जल लव कणिका पीता सकृतपि यस्य मुरारी समर्चा तस्य यमः किम कुरुते चर्चा। और गीता स्वयं कहती है, स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्। इस धर्म का थोड़ा सा भी अंश आपको बहुत बड़े भय से बचाता है। प्रधानमन्त्रिणा तावत् ग्रन्थलोकार्पणावसरे प्रोक्तं यत् अयं ग्रन्थः भारतस्य वैचारिक स्वतन्त्रतायाः सहिष्णुतायाश्चापि प्रतीकभूतः। निज दृष्टिकोणं स्वीय विचारं च प्रतिपादयितुं प्रतिजनं प्रेरयति। श्रीमद्भगवद्गीता रूपोऽयं ग्रन्थविशेषः कस्मैचित् ज्ञानमात्र ग्रन्थः, कस्मैचित् सांख्यशास्त्रम्, अन्यस्मै च योगसूत्रम्, अपरस्मै च कर्मपाठः वर्तते इयं गीता। गीता के विश्व रूप ने महाभारत से लेकर आजादी की लड़ाई तक हर कालखंड में हमारे राष्ट्र का पथ प्रदर्शन किया है। आप देखिए, भारत को एकता के सूत्र में बांधने वाले आदि शंकराचार्य जी ने गीता को आध्यात्मिक चेतना के रूप में देखा। गीता को रामानुजाचार्य जैसे संतों ने आध्यात्मिक ज्ञान की अभिव्यक्ति के रूप में देखा। स्वामी विवेकानंद जी के लिए गीता अटूट कर्मनिष्ठा और अदम्य आत्मविश्वास का स्रोत रही है। गीता श्री अरबिंदो के लिए तो ज्ञान और मानवता की साक्षात अवतार थी। गीता महात्मा गांधी की कठिन से कठिन समय में पथ प्रदर्शक रही है। गीता नेताजी सुभाष चंद्र बोस की राष्ट्रभक्ति और पराक्रम की प्रेरणा रही है।
ये गीता ही है जिसकी व्याख्या बाल गंगाधर तिलक जी ने की और आजादी की लड़ाई को एक नई ताकत दी, नई ऊर्जा दी थी। सनातन ग्रन्थस्य अस्य लोकार्पणावसरे प्रधानमन्त्रिणा स्वीये भाषणे श्रीमद्भगवद्गीतायाः समुद्धृताः 10 श्लोकांशाः ये सन्ति सिद्ध्यन्ति च सर्वथा सर्वदा च जीवन समुन्नतिकारकाः। गीता के माध्यम से भारत ने देश और काल की सीमाओं से बाहर पूरी मानवता की सेवा की। गीता तो एक ऐसा ग्रंथ है जो पूरे विश्व के लिए है, जीव मात्र के लिए है। दुनिया की कितनी ही भाषाओं में इसका अनुवाद किया गया, कितने ही देशों में इस पर शोध किया जा रहा है, विश्व के कितने ही विद्वानों ने इसका सानिध्य लिया है। भारतस्य अक्षुण्णां बौद्धिकीं चेतनां परम्परां च श्रीमद्भगवद्गीतायाः माध्यमेन सम्प्रस्तूय समग्र दर्शन सारख्यापीनि भाष्याणि इमानि निश्चितरूपेण भारतस्य ज्ञान संपदायाः अनन्तकोटि विस्तार रूपाणि एव वर्धतेतरां भाष्य संपत् समन्विता इयं दिव्या श्रीमद्भगवद्गीता। वार्तावल्यै सुनीलः जोशी। गौरवास्पदमिदं नूनम् अनेन अशेषेऽपि जगति श्रीमद्भगवद्गीतां प्रति कौतूहलं वर्धयिष्यते। भारतस्य संस्कृतिः शास्त्रसम्पच्च निश्चयेन सम्पूर्णमपि जगत् स्वप्रभया प्रकाशयति। प्रियवीक्षकाः, नूतनपदसङ्कल्पनाभिः अर्थगाम्भीर्यसंयुतकृतिभिः किं वा नित्यनवीनरचनाभिः सततं संवर्धते अस्माकं वाङ्मयमिदम्। पदे पदे यन्नवतामुपैति तदेव रूपं रमणीयतायाः। अस्य साक्षात् प्रमाणमेव वर्तते अद्यतनः तृतीया प्रभागीयातिथिः कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालयीयः युवकविः डॉक्टर परागः जोशी। तर्हि आस्वादयामः सुकवेः कोमलकाव्य कौशलरचनायाः यात्रानुभवान् विशिष्ट साक्षात्कारक्रमेऽस्मिन्। वार्तावल्याम् अद्य विशेषसंवादाय विशिष्टातिथिरूपेण समुपस्थितो वर्तते सहायकप्राध्यापकः डॉक्टर पराग जोशीवर्यः। अमुना 5 ग्रन्थानां प्रणयनमपि विहितमस्ति। युगपदेव 9 पुस्तकानां सम्पादकोऽपि वर्तते जोशीवर्यः। साहित्य सौहित्य समर्जित मेधा मंडितः सर्वश्लाघ्यचरितोऽयं सम्प्रति रामटेकस्थ कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य साहित्य विभागस्य सहायक प्राध्यापक पदेन सममेव आधुनिक भाषा विभागस्य अध्यक्ष पदमपि अलङ्कुरुते। भवन्तः युव साहित्यकाराः सन्ति। संस्कृतं कदा प्रभृति भवद्भिः अधीतं, तत्र संस्कृतं प्रति भवतः आसक्ति कथं समजनि तद्विषये ज्ञाप्यताम्। विज्ञानविषयस्य यद्यपि अहं छात्रः, तथापि तिरुपतिस्थ राष्ट्रियसंस्कृतविद्यापीठे यदा प्रवेशं स्वीकृतवान्, तदनन्तरं संस्कृतजगत् कियद् विशालं वर्तते, कति विषयाः तत्र समाविष्टाः, केचते नूतनाः विषयाः इत्यादिकं मया अवगतम्। एवं संस्कृतविज्ञानप्रदर्शिनी द्वारा मया विज्ञानस्य सर्वेपि विषयाः मूलतया संस्कृते कथं निहिताः सन्ति इति अवगतम्। एवं तदा अहम् आगतः। इदं कथ्यते यत् बाल्ये ये संस्काराः अस्माकं मनसि निधीयन्ते, तेषां मार्गम् अपहाय अपरमार्गेण गमनं दुष्करम् इति। भवद्भिः तद् विज्ञानमार्गम् अपहाय संस्कृतमार्गः कथम् अवलम्बितः तद्विषये ज्ञाप्यताम्। नूनं पश्यन्तु, संस्काराः ये भवन्ति ते मनुष्यस्य मनसि भवन्ति। एवं अतः तेन कदापि हीयन्ते। एवं एतत् सर्वमपि भौतिकम् अध्ययनं केवलम् उपजीविकायाः निमित्तमेव पठनीयमिति अस्माकं संस्कृतिरेव नास्ति। तं ज्ञानपन्यं वणिजं वदन्ति इति वयं जानीमः। तस्मात् अध्ययनम् एतद् केवलम् उपजीविकानिमित्तं यदि चिन्त्यते चेत् तद् भिन्नः विषयः सः। मनसि
यत्किञ्चित् नूतनविषयस्य ज्ञानं प्राप्तुं या इच्छा भवति, मनीषा भवति, एवं सा वस्तुतः वास्तविकी ज्ञानपिपासा, तच्च अहं प्राप्तुम् इच्छामि स्म। तस्मात् आधुनिकविषयस्य यद्यपि छात्रः आसं, किन्तु मनसा सर्वेपि संस्काराः भारतीयाः इति कारणेन अस्माकं मूलं ज्ञातुं पुनरेकवारम् अहम् अस्मिन् विषये प्रविष्टः। भवान् विज्ञानतः संस्कृतं प्रति आगतवान्, ततः च काव्ययात्रा कदा प्रारब्धा? कीदृशीषु परिस्थितिषु भवता काव्यलेखनं प्रारब्धं? सत्यं, यदा अहं संस्कृतक्षेत्रं प्रविष्टः तदा प्राथमिकवर्षे तु केवलं संस्कृतसम्भाषणकौशल्यम् अधिगन्तुमेव मम प्रयासः आसीत्। षण्मासेषु यथाशक्तिः मया संस्कृतसम्भाषणाय प्रयासः विहितः। एवं तस्मिन्नेव काले कदाचित् लघु लघु श्लोकानां लघु लघु पद्यानां रचनां कर्तुम् उद्युक्तः अभवम्। यदा अहम् उद्योगं प्राप्तवान् तत्पश्चात् सम्प्रति किम् अध्ययनं समाप्तम्, उद्योगः प्राप्तः, तर्हि अध्ययनस्य विनिमयः यदा क्रियमाणः आसीत् तस्मिन् समये मया चिन्तितं मम अध्ययनं यदि अनुवर्तनीयं चेत् मया इतोपि किञ्चित् अग्रे करणीयं। तत् किं चेत् साहित्यस्य छात्रः इति कारणेन साहित्यपाठनसमये सा प्रेरणा मया काव्यपाठनेन प्राप्ता। यदा काव्यं पाठयन् आसं तदा काव्यं लिखेयम् इत्यपि मनसि भावः। अस्तु आचार्य, भवान् छन्दोबद्धरचनां करोति, अतः अधुनातन ये युवानः सन्ति, अधुनातनाः युवानः, ते छन्दोमुक्तां रचनां कुर्वन्ति। ततः गीतिकां प्रति गलज्जलिकां प्रति विशेषतः अथवा सविशेषम् आकृष्टाः सन्ति। भवान् तथापि छन्दोबद्धामेव रचनां करोति, तद्विषये ज्ञाप्यताम्। संस्कृतभाषायाः यः मूलस्वभावः अस्ति, एवं प्रकृतिः या वर्तते, सा प्रकृतिः छन्दोबद्धा अस्ति। एवं सर्वेपि महाकवयः स्वीयवृत्तबद्धरचनायाः द्वारा एव महाकवयः अभवन्। एवं सा संस्कृतिः, सा भाषायाः प्रकृतिः अग्रे रक्षणीया चेत् एवं तत्र छन्दोबद्धरचनायामेव प्रयासः भवेत्। एवं यदि मूलं कालान्तरे विनष्टं भवेत् तर्हि नूतनानां काव्यप्रकाराणामेव माध्यमेन इयं भाषा अग्रे नेतुं न शक्यते इति मम विचारः। अतः प्रकृतिं स्वभावं च रक्षयितुं सायासम् अहं वृत्तबद्धमेव पद्यं रचयामि। अस्तु मान्यमहोदय, एवमुच्यते यत् प्रयोजनम् अनुद्दिश्य नमन्दोऽपि प्रवर्तते। काव्यलेखनसन्दर्भे सूक्तिरियं कियती प्रभाविनी अस्ति, अथवा अस्मिन् विषये भवतः मन्तव्यं किमस्ति? कृपया प्रतिपाद्यताम्। किञ्चित् कार्यं प्रयोजनम् अनुद्दिश्य न क्रियते, किन्तु काव्यरचना तथा न स्यात्। स्वान्तः सुखाय काव्यं भवतु इति मे मतिः। पुरस्कारप्राप्तये, उपलब्ध्यर्थम् अथवा किञ्चित् प्रतिष्ठाप्राप्त्यर्थं काव्यरचना सम्प्रति जायमानाः सन्ति इति आक्षेपः ईषत् सत्यं रूपेण एव वर्तते। तस्मात् संस्कृतभाषायाः प्रौढत्वं प्रगल्भत्वं तस्याः रक्षयितुं स्वान्तःसुखाय काव्यं भवतु इति मम स्पष्टः विचारः। गुरूपदेशात् उपदेष्टुं शास्त्रम् अल्पधियोऽपि सन्ति, किन्तु वास्तविकं काव्यं तदेव यद् कविं रमयति, सहृदयं रमयति। तस्मात् स्वान्तःसुखाय यदि काव्यं लिख्येत, स्वान्तःसुखाय यदि काव्यरचना जायेत, तर्हि तत् काव्यं जनान् अपि अवश्यम् आनन्दयति, आह्लादयति। अत एव खलु कालिदाससदृशाः महाकवयः न कस्यापि पारितोषिकस्य, न कस्यापि उपाधेः निमित्तं काव्यं लिखितवन्तः, अपि तु स्व आनन्दनिमित्तमेव। भवान् आधुनिकः कवि, आधुनिकविषयेषु अधुनातनघटनासु च भवान् अतीव दत्तावधानः। तासु विषयेषु अपि भवान् लिखति काव्यम्। अस्माभिः श्रुतपूर्वं यद् भवता
यत् प्रधानमन्त्रिणा प्रचालितम् अभियानम् आसीत् बेटी बचाओ बेटी पढ़ाओ, तद्विषये अपि काव्यं लिखितं। कृपया तस्य लेखनस्य लेखनभूमिः का, तत् काव्यं च किं, तद्विषये उच्यताम्। गतवर्षे यदा अस्माकम् ओलिम्पिक् क्रीडायां साक्षी एवं सिन्धु सुवर्णपदकं ताभ्यां प्राप्तं, तस्मिन् सन्दर्भे ममापि गृहे मम कन्यारत्नम् आगतं, पुत्र्याः जन्म अभवत्। तर्हि कन्यापिता इति भावना मनसि या आगता, ताम् अहं कवितामाध्यमेन प्रस्तुतवान्। श्राव्यताम्। वंशवर्धापको दीपको कोऽपि स्यात्, वंशवर्धापको दीपको कोऽपि स्यात्, दीपिकेयं कथं वंशवर्धापिका, व्यर्थचिन्तां च हित्वा क्षणं चिन्त्यतां, व्यर्थचिन्तां च हित्वा क्षणं चिन्त्यतां, जीवने शाश्वतं कन्यकावर्धतां, जीवने शाश्वतं कन्यकावर्धताम्। अतीव शोभनं, मनोहरम्। अस्तु मान्य महोदय, अस्माभिः सह सम्भाषणसाधनार्थं भवता समयः कल्पितः, तदर्थं भूरि भूरि धन्यवादाः। धन्यवादाः सर्वेभ्यः। अहो परागस्य अन्वर्थकता। नूनं स्वनामानुकूलेन एव काव्यसौरभेण सर्वे काव्यास्वादकाः स्युः आह्लादिताः। काव्यश्रवणमिदं तु साक्षात् स्पर्धागीतपरं सङ्गीतश्रवणं स्मारयति माम्। आम्, यतोऽस्ति अद्य तु अस्मदीयगीतानुवादस्पर्धायाः विजेतॄनामालक्ष्य गीतानुवादख्यापनदिनम्। अयि सङ्गीतप्रियाः दर्शकाः, तर्हि अद्य पुनरपि ख्याप्यते अस्मदीयनिर्णायकैः विजेतृरूपेण डॉक्टर हरेकृष्ण मेहरवर्यः एव। असौ आचार्यचरः अस्मदीयगीतानुवादस्पर्धायाः द्वित्रेष्वनुवादकेषु वर्तते नूनम् अन्यतमः। तदनूदितं गेयतानुकूलितं च गीतं गायति स्वमधुरस्वरेण कुलदीपः जोशी। लुप्तश्चन्द्रमा विमुक्ताम्बरम्, नेत्रे वै सर्वा सर्वरीगन्ता, निद्रा वा कीदृक् त्वामप्यायाता। हो लुप्तश्चन्द्रमा विमुक्ताम्बरम्, नेत्रे वै सर्वा सर्वरीगन्ता, निद्रा वा कीदृक् त्वामप्यायाता। हो लुप्तश्चन्द्रमा। मत्तो यदा समीरो वह, मत्तो यदा समीरो वह, हृत्कलिर्यं प्रफुल्लाभवत्, मनसोयनं समान्दोलितम् आकारयतामवश्यम्। ओहो लुप्तश्चन्द्रमा विमुक्ताम्बरम्, नेत्रे वै सर्वा सर्वरीगन्ता, निद्रा वा कीदृक् त्वामप्यायाता। हो लुप्तश्चन्द्रमा। तारावली च दृश्योच्चया, तारावली च दृश्योच्चयः, सर्वं चलत् समं तद्मया, परितो चलत् हि नैकैङ्गितं, कस्यापि वैभवत्वम्। ओहो लुप्तश्चन्द्रमा विमुक्ताम्बरम्, नेत्रे वै सर्वा सर्वरीगन्ता,
निद्रावा कीदृक्त्वमुप्यायाता हो लुप्तश्चन्द्रमा शब्द माधुर्यं भावख्यापनं च सम्यक् संस्थापितं गीतेऽस्मिन्। दर्शकाः, अधुनास्ति कालः नूतनस्पर्धा गीतप्रख्यापनस्य। प्रियवीक्षकाः, प्रस्तुतमस्ति अस्माभिः चितं नवीनं स्पर्धा गीतमिदम्। ऊंचे घर वाली हो या गलियों की रानी, कोई हो तुम रहती हो कहीं, तुमसे बढ़ के यारा कौन, हमको तो तुमसे है कांची, अरे हे कांची ओ प्यार। अयि दर्शकाः, एतस्य गीतस्य यथा शुद्धम् अनुवादं विधाय प्रेषयन्तु भवन्तः। अत्रोल्लिखितकालाभ्यन्तरे भवन्तः पत्रप्रतिक्रियादि प्रेषणाय एवमेव अन्तर्जालसङ्केतानां समुचितप्रयोगं विधाय अस्मान् कृतार्थयन्तु इति निवेदनम्। प्रियवीक्षकाः, इदानीं समयोऽस्ति समायातः प्रयाणस्य। तर्हि पुनरागमनाय अस्मान् अनुज्ञापयन्तु भवन्तः। नमो नमः। रात्रि हेवं सिक्ते व्ययं, रात्रि हेवं सिक्ते व्ययं, करयोः करौ च स्यास्युः साकं, ब्रूयामेवं हितां हृद्वचं, पीडयनाधुना तम्। ओहो लुप्तश्चन्द्रमा विमुक्ताम्बरं, नेत्रे वै सर्वा शर्वरी गन्ता, निद्रावा कीदृक्त्वमुप्यायाता हो लुप्तश्चन्द्रमा, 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 लुप्तश्चन्द्रमा।